कुमुकेन समं वार्ता न रुचिं जनयत्यतः आमृतेस्तु कथं कालः क्षपितव्यस्त्वया मुना नारद उवाच इति मातुर्वचः श्रुत्वा दमयन्ती भृशातुरा मातरं प्राह तन्वङ्गी मयि सकृतनिश्चया किं मुखेन च रूपेण मूर्खस्य च धनेन किं किं राज्येनाविदग्धस्य रसमार्गविदोऽस्य च हरिण्योऽपि वने धन्ययानादेन विमोहिताः मातप्राणान् प्रयच्छन्ति धिङ्मूर्खान् मानुषान् भुवि नारदो वेति यां विद्यां मातः सप्तस्वरात्मिकां तृतीयः कोऽपि नो वेद शिवाधन्य पुमान् किल मूर्खेन सह संवासो मरणं तत्क्षणे क्षणे रूपवान् धनवांस्त्याज्यो गुणहीनो नरः सदा धिङ्मैत्रीमूर्खभूपाले वृता गर्वसमन्विते गुणज्ञे भिक्षुके श्रेष्ठा वचनात्सुखदायिनी स्वरज्ञाग्रामवित्कामं मूर्छनाज्ञानभेदभाक् दुर्लभपुरुषश्चाष्टरसज्ञो दुर्बलोऽपि वै यथा नयति कैलासं गङ्गा चैव सरस्वती तथा नयति कैलासं स्वरज्ञानविशारदः स्वरमानं तु यो वेद स देवो मानुषोऽपि सन् सप्तभेदं न यो वेद न पशुसुरराडपि मूर्छनातानमार्गं तु श्रुत्वा मोदं न याति यः स पशुः सर्वथा ज्ञेयो हरिणा पशवो न हि वरं विषधरः सर्पः श्रुत्वा नादं मनोहरम् अश्रोत्रोऽपि मुदं याति धिक्सकर्णांश्च मानवान् बालोऽपि सुस्वरं ज्ञेयं श्रुत्वा मुदितमानसः जायते किन्तु ते वृद्धा न जानन्ति दिघस्तु तान् पिता मे किं न जानाति नारदस्य गुणान् बहून् द्वितीयः सामगो नास्ति त्रिषु लोकेषु तत्समः तस्मादसौ मया नूनं मृतपूर्वं समागमात् पश्चाच्चापवशाज्जातो वानरास्यो गुणाकरः किन्नरान् प्रयाकस्य भवन्ति तुरगाननाः गानवेद्यासमायुक्ताः किं मुखेन वरेणः पितरं ब्रूहि मे मातर्वृतोऽयं मुनिसत्तमः तस्मात् त्वमाग्रहं त्यक्त्वा देहि तस्मै च मां मुदा नारद उवाच इति पुत्र्यवचः श्रुत्वा राज्ञी राज्ञेऽन्यवेदयत् आग्रहं सुन्दरी ज्ञात्वा सुताय नारदे मुनो विवाहं कुरु राजेन्द्र दमयन्त्या शुभे दिने मुनिना स च सर्वज्ञो वृतोऽसौ मनसानया
नारद उवाच इति संचोदितो राज्ञा संजय पृथ्वीपतिः चकार विधिवत् सर्वं विधिं वैवाहिकं ततः एवं दारग्रहं कृत्वा वानरास्य परन्तप स्थितस्तत्रैव मनसा दह्यमानेन चान्वहम् यदा गच्छत्राजसुता सेवार्थं मम सन्निधौ अभवं दुःखसन्तप्त तदाहं वानराननः दमयन्ति तु मां वीक्ष्य प्रफुल्लवदनाम्बुजा शोकं वानरवक्त्रत्वान्न चकार कदाचन एवं गच्छति काले तु सहसा पर्वतो मुनिः कुर्वंस्तीर्थान्यनेकानि द्रष्टुं मां समुपागतः मया तीमानितप्रेम्णा पूजितश्च यथाविधि आसीन आसने दिव्ये वीक्ष्य मां दुःखितो ह्यभूत् कृतदारं वानरास्यं दीनं चिन्तातुरं भृशं दयावान् मामुवाचेदं पर्वतो मातुलं कृशं मया नारदकोपात्वं शप्तोऽसि मुनिसत्तम निष्कृतिं तस्य शापस्य करोम्यद्य निशामय भवत्वं चारुवदनो मम पुण्येन नारद दृष्ट्वा राजसुतां चित्ते कृपा जाता ममाधुना नारद उवाच मयापि प्रवणं चित्तं कृत्वा श्रुत्वास्य भाषितम् अनुग्रहकृतः सद्य तस्य शापस्य तत्क्षणात् भागिनेयतवाप्यस्तु गमनं सुरसद्मणि शापस्यानुग्रहकामं कृतोऽयं पर्वताधुना नारद उवाच जातोऽहं चारुवदनो वचनात् तस्य पश्यतः